नम नमस्ते अस्तोधन बाहुभ्यात नम या दीषु शिव तमा शिव बभूव देधनु शिवा शव्या या तवत या नो रुद्रमृया या ते रुद्र शिवा तनोरखोरा पाप काशिनेस्तुवाशन तया मा गिरीशंताशुम गिरीशन त हते बिहर्ष स्त विभर्षस्तवे सेवाङ्गी प्रताम् गुरुवाहि पुंसे पुरुषन् जगद शिवेन पचसात्त्वा गिरिशाच्छा वदामसि यथा नः सर्वमिजगत् यक्ष्मगुंसुमनासद अध्य वोचदरि भक्ता प्रथमो दैव्याभिजगो अही कुश्च सर्वा अञ्जम्भयन् सर्वाश्च यातु धान्यः अरव्यस्थाम्रो अरुणभूत बभ्रुस्तु मङ्गलः ते चे मा गुम्भृत्रा अभितो दीक्षो सिता सहस्रसो वैशा कुम्भेणीमहे असव्यासर्पति नेलग्रे वा विलोहितः भूतैनम् गोपा अदृशन् अदृशन् मृदहार्यः भूतैनम् विश्वा भूतानि सृष्टो मृदयाति नः नमो अस्तु नीलग्रे वाय सहस्राक्षाय भीषुषे श त्वारोहन्तेभ्यो नमः प्रमुञ्च धन्वनस्त्वमुभयो रात्रियोर्ज्याम् याश्च ते हस्तैशवः पराता भगवो वप अवतत्य धनुस्त्वगुं सहस्राक्षस्य ते चुधे निशीर्य शल्यानाम् खा शिवो नः सुमना भव विद्यन् धनुः अरेषन् नस्येषव आभुरस्य निषङ्गदिः या ते हेतिर्मेढुष्टमहस्ते बभूव ते धनुः तया स्मान् परिभूय नमस्ते अस्वायुधाय नातय दुष्टवे उभाभ्यामुत ते न बाहुभ्याम् तव परितेथन्वनो हेति रस्मान्नुरक्तुभिश्वतः अथो य इचुनिस्सवारे हितम् నమస్తే అస్సు భగవన్ విశ్వేరాయ మహాదేవాయ త్యంబకాయ త్రిపురాంతకాయ త్రికాగ్ని కాళాయ కాని రుద్రాయ నీలకంఠాయ మృత్యుంజయాయ సర్వేరాయ సివాయ శ్రీమన్ మహాదేవాయ నమోరణ్యవాహ వేసే దిశాచ పదయ భోగమో వృక్షేభ్యోహరికేసేభ్య పశూనాం పతయే భోగమ సస్ राय कृशीनेपथीनाम् पतयेन भो नमो बभृशाय विव्याधिने नानाम् पतयेन भो नमो हरिकेशायोपभीतिने कुष्ठानाम् पतयेन नमो भवस्य हेचै जगताम् पतये नो नमो रुद्राय तथाभिरे क्षेत्राणाम् पतये नो नमः सूत्राय हन्ताय वदानाम् पतये नमो नमः रोहिताय स्थपतये वृक्षाणाम् पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणाम् पतये नमो नमो భువంతైవారిత ఔషధీనాం పతయన మో నమ ఉచ్చేర్ఘోషాయక్రందయే పతీనాం పతయన మో నమ పృత్ర భీతం పతయే నమ అసహమానాయ ని ఆ వ్యాధిని నాంపత నమో నమ కకుభాయంగిణే స్నాంపతయోనమో నిశంగిణ యూధిమే తస్కరా నా పతయన మో నమో వంచదే పరివంచే సాయో నా పతయన బోనమో నిచేరవే పరిచయారణ్యా నాం పతయేన మో నమస్రుకామిభ్యో జిగారుం సద్భో ముష్ణాం పదయన మో నమోసి మో నక్ नाम् पतयेन ना भो नमः उष्णे चिने गिरिजराजकुरुञ्चा नाम् पतयेन ना भो नमः इषु मद्भोदम् द्वाविभ्यश्च